अहम अजय पेंसे सर्वेषां स्वागतं व्याहरामि। अद्य श्रावण शुद्ध पौर्णिमा अस्ति। एषा तिथि ही महत्वपूर्णा। श्रावण शुद्ध पौर्णिमा नाम रक्षाबंधनम्। अपितु भारत सर्वकारस्य शिक्षा मंत्रालयस्य आदेशानुसारं प्रतिवर्षं श्रावण पौर्णिमायां संस्कृत दिनं परिपाल्यते। तर्हि उपस्थितेभ्यः सर्वेभ्यः रक्षाबंधनस्य तथा च संस्कृत दिनस्य हार्दाः शुभाशयाः। अस्माकं मुंबई विद्यापीठस्य संस्कृत विभागः प्रतिवर्षं संस्कृत सप्ताहस्य आयोजनं करोति। एतां परंपरां अनुसृत्य अस्मिन् वर्षे अपि संस्कृत सप्ताह समारोहः आयोजितः। अधुना कार्यक्रमस्य प्रारंभः मुंबई विश्वविद्यालय गीतेन कुर्मः। Should I play the song? Should I play the university song? Yes, yes, please, please. कॉम्बट करायचा हा राहू दे बला Yeah.
धन्यवादाः। सुश्राव्यं खलु अस्माकं विश्वविद्यालयस्य गीतम्। अधुना प्रास्ताविकभाषणार्थं तथा च सर्वेषां स्वागतं कर्तुम् अहं संस्कृतविभागप्रमुखां मान्यां डाक्टर् सुचित्रा ताजणे महोदयां प्रार्थये। सुचित्रा ताजणे महोदया, नमो नमः। ध्वनिः श्रूयते वा? आम् आम् आम्। अस्तु, नमो नमः। धन्यवादः अजय। मुंबई विश्वविद्यालयस्य संस्कृत विभागस्य संस्कृत सप्ताह समारोहे भवतां सर्वेषां हार्दं स्वागतम्। सर्वेभ्यः संस्कृतानुरागिभ्यः, अध्यापकेभ्यः, छात्रेभ्यः च अत्र भवन्तः अध्यक्षपदं अलंकुर्वाणः डॉक्टर सुहास पेडणेकर महोदयःभ्यः, डॉक्टर राजेश खरात महोदयेभ्यः तथा शिरीष भेडसगावकर महोदयेभ्यः संस्कृत दिवसम् उपलक्ष्य प्राथम्येन हार्दिकी शुभकामना तथैव स्वागतम्। श्रावण पूर्णिमायां संस्कृत दिनं मन्यते इति वयं सर्वें जानीमः। तस्मात् पूर्वं दिनत्रयं अनन्तरं दिनत्रयं च संस्कृत सप्ताह रूपेण अपि आचरन्ति केचन संस्कृत प्रेमिनः अथवा संस्कृत मास रूपेण अपि सादरी कुर्वन्ति जनाः। अधुना तत् कारणात् सर्वत्रं संस्कृत वायुमण्डलं जातं इति अनुभवामः वयम्। अद्य श्रावण पूर्णिमा इत्युक्ते रक्षाबन्धनम्, बन्धु भगिन्यः प्रेम प्रतीकं तथा भगिन्यः रक्षणस्य व्रतमेव धारयति। न केवलं व्रतम् अपि तु भ्राता आजीवनं तस्याः रक्षणम् अपि करोति। रक्षाबन्धनस्य दिने संस्कृत दिनमपि तदेव सूचयति इति अहं मन्ये। अतः संस्कृतस्य रक्षणमपि करणीयम्, एतत् अस्माकम् एव कार्यम्। तर्हि स्वयमेव कटिबद्धः भवन्तु, यत् किमपि संस्कृतस्य रक्षणार्थं भवद्भिः कर्तुं शक्यते तत् अवश्यमेव करणीयम् इति मनसि दृढं निश्चयं कुर्वन्तु अस्मिन् दिने। तथैव एकनिमिषं, किमपि जातं। पुराणम् इति एव न साधु सर्वं, न चापि काव्यं नवमिति अवध्यम्। एताम् उक्तिम् अनुसृत्य करोना आपत् प्रसंगे अस्माकं संस्कृत विभागस्य अस्मिन् वर्षस्य संस्कृत दिनं ऑनलाइन पद्धत्या इत्युक्ते आभासी माध्यमेन आचर्यते। संस्कृत दिनम् उपलक्ष्य संस्कृत सप्ताह समारोहः सभाजयति अथ व्याख्यानमालायाः श्वःतः समायोजितम्। अगस्त मासस्य नवम दिनांक पर्यंत चतुर्वादनतः पंचवादन पर्यंतं प्रतिदिनं भविष्यति। व्याख्यानमालायाः शीर्षकम् अस्ति मुंबई विद्यापीठस्य संस्कृत विभागस्य स्त्री वैभवम्, यस्मिन् संशोधनस्य अंतरंगः इति व्याख्यानस्य विषयः अस्ति। भोः, भवद्भिः मनसि प्रश्नम् उत्पन्नं जातं भवेत् यत् किम् अस्ति एतत्। उत्तरं ददामि यत् मुंबई विद्यापीठस्य संस्कृत विभागस्य छात्रः, किन्तु उज्ज्वल प्रतिभया मुंबई विद्यापीठे न केवलं प्राध्यापक रूपेण कार्यरता अपि तु उच्च उच्चतर पदानि अलंकुर्वाणः, यथा डॉक्टर उमा वैद्य महोदया कुलगुरु पदम अलंकृतवती, डॉक्टर गौरी मौलिकर महोदया सा अपि प्रभारी कुलगुरु पदम
धारितवती अलंकृतवती तथा अधुना अपि संचालक रूपेण विश्व विश्वविद्यालयस्य कार्यं सा चिन्मय विशन्स्य कार्यं प्रचालयति। तथैव मंजूषा गोखले महाभागा परिणीता देशपांडे महाभागा सा अपि संचालक रूपेण अधिष्ठाता रूपेण कार्यरता सन्ति। तदनन्तरं आसावरी भगिन्यः अपि यंगून मध्ये डायरेक्टर पदे तथा साहित्य तत्व कला अस्य कार्यकर्ता रूपेण सा तत्र कार्यं करोति। नंतर समीरा गुजर महाभागा या अस्ति सा अभिनेत्री चित्रपट क्षेत्रे कार्यरता अस्ति। अतः एवं अस्माकं वैभवमेव यहा स्त्रियः सन्ति तासां सन्मानार्थं व्याख्यानमालायाः आयोजनं कृतमेव। अतः शीर्षकम् अस्ति मुंबई विद्यापीठस्य संस्कृत स्त्री वैभवम्। एवं कृत्वा छात्राणां पुरतः संस्कृतस्य नीति रीति कृति रूपेण यथार्थ मार्गदर्शक दीपस्तंभः दृष्ट्वा किमपि अशक्यं नास्ति इति भावना उद्बोधनीया इति चिन्तनम् अस्ति। व्याख्यानस्य विषयः संशोधनस्य अन्तरङ्गः अपि उद्बोधकः अस्ति। न तत् ज्ञानं न तत् शिल्पं न सा विद्या न सा कला न स योगो न तत् कर्मं संस्कृते यस्मिन् यत् न दृश्यते। अतः संस्कृतभाषायां कथं संशोधनं करणीयं किं नूतनं विचारः करणीयम् एवं सर्वं किं केवलं संस्कृतभाषा कृते एव नैव नैव या कापि भाषा भवतु छात्राणां कृते भाषा ज्ञानं तथा भाषायां किं किम् उक्तं कथम् उक्तम् अस्य ज्ञानम् आवश्यकमेव। तस्य विश्लेषणं वा चिकित्सकं दृष्ट्या चिन्तनमपि आवश्यकमेव। तद्दृष्टिः एव संशोधनं। तत् संशोधनं कथं करणीयं संशोधनस्य नवनवोन्मेषं कथं द्रष्टव्यं कथं संशोधनम् अग्रे नेतव्यं येन संशोधनम् उत्तमतया पूर्णतां भवेत्। सर्व प्रश्नानां उत्तराणि व्याख्यानमालायाम् एव लप्स्यते। अस्यां व्याख्यानमालायां ये के छात्राः संशोधकाः प्राध्यापकाः आगमिष्यन्ति ते ज्ञानशुधा तृप्ति निश्चयेन अनुभविष्यन्ति इति मे मनसि दृढा आशा अस्ति। डॉक्टर अनिता मिश्रा महोदयाः नागरिका कवितायाः कानिचन काव्यपंक्तिः अहं वदामि। स्वदेशे परंपरा सदैव लालनीया देशस्य विधयः सर्वे पालनीयः द्रष्टाचारं देशात् दूरीकरवाणि कर्तव्य पालने सदा रता भवानी संस्कृत राष्ट्रभाषा भवेत् इयं प्रथमकारिका अहं स्वतंत्र देशस्य नागरिका अस्तु। विस्तारभयात् विरमामि अहं पुनश्च एकवारं संस्कृत दिनस्य शुभकामना धन्यवादः। सूत्रम् अजयस्य हस्ते ददामि। धन्यवादाः सुचित्रा ताजणे महोदया। मुंबई विद्यापीठस्य मानव्य शाखायाः अधिष्ठातारः माननीयाः डॉक्टर राजेश खरात महोदयाः अत्र उपस्थिताः। महोदयस्य परिचयं दातुं अहं विभागस्य मान्यां सहायिका प्राध्यापिकां डॉक्टर माधवी नरसाय महोदयां प्रार्थये। डॉक्टर माधवी नरसाय महोदया एकच मिनिट मी घेतो आहे। मी प्रोफेसर पेडणेकर बोलतोय। मला ही नंतर एक प्रोग्राम आहे त्यामुळे मला जरा लवकर तुम्ही हे कराल। हो तुम्ही आता बोललात तरी चालेल सर, हरकत नाहीये। चालेल का? हो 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 मी सुचित्रा ताजणे बोलते। तुम्ही बोला आणि तुम्ही दुसरा कार्यक्रमाला जा। ओके ओके चालेल, हरकत नाहीये। ओके थँक्यू। मग तुम्ही जरा करा सर, तुम्ही मग राहा आणि तुम्ही जरा आहे। येस सर, मी शेवटपर्यंत थांबेल। ओके थँक्यू। मी बोलू का डायरेक्टली? अस्माकं महत् भाग्यं यत् अद्य अस्माकं विद्यापीठस्य कुलगुरुः माननीयाः डॉक्टर सुहास पेडणेकर महोदयाः अध्यक्ष रूपेण अत्र उपस्थिताः। अधुना अध्यक्षीय भाषण द्वारा अस्माकं उद्बोधनं कर्तुं अहं माननीयान् कुलगुरुन् डॉक्टर सुहास पेडणेकर महोदयान् संप्रार्थये। सर्वे महोदया नमो नमः। अयि मान्या श्री धेडसगावकर महोदयाः,
संस्कृत प्रेमी जनाः विद्यार्थी मित्राणि च प्रतिवर्ष वयं रक्षाबंधन दिवसं संस्कृत दिनं इति आचारमः एवं आद्य संस्कृत दिवसं दिवसस्य अस्य हार्दा शुभाशयाः संस्कृत विश्वेश्वराः प्राचीनाः भाषा भवन्ति तासु एका प्राचीनतमा भाषा नैकः भाषा कालस्य उदरे विलुप्तः किन्तु संस्कृतम् अद्यापि जीवित स्वयं विकसति अन्य भाषा विकसति शाळेत असताना थोडं संस्कृत शिकलो होतो तोपर्यंत मला वाटतं आता एवढंच मला संस्कृत मध्ये सुरुवात करता आली कदाचित याच्या पुढे आणखी संस्कृत शिकून आणखी संस्कृत मध्ये बोलायला नक्कीच आवडेल एवढी सुंदर भाषा सर्वप्रथम मुंबई विद्यापीठाच्या संस्कृत डिपार्टमेंटचं मी कौतुक करतो की त्यांनी आज हा संस्कृत दिनाचा कार्यक्रम आखलेला आहे आणि पुढचा आठवडाभर ते अनेक कार्यक्रम करणार आहेत आणि हीच संस्कृत डिपार्टमेंटची जी परंपरा आहे ती पुढे नेत आहात आपण सर्वजण त्यामुळे सध्याच्या संस्कृत विभागाच्या प्रमुख त्याचे अधिष्ठाता आपण सर्वजण उपस्थित आणि 1963 साली स्थापन झालेला संस्कृत डिपार्टमेंटने आतापर्यंत बरेच प्रोग्राम्स किंवा बरेच कार्यक्रम हाती घेतलेले आहेत आणि संस्कृत भाषा पुढच्या पिढीपर्यंत चांगल्या रीतीने कशी नेता येईल यासाठी तुम्हा सर्वांचा प्रयत्न आहेत याबद्दल तुम्हा सर्वांचं अभिनंदन आपण सर्वजण ओळखतो आहोत की संस्कृत इज द real wealth that is given to the whole world by our ancient India. And Sanskrit literature is the real ocean containing millions and millions of pearls. आणि अशा या संस्कृत भाषा नवीन पिढीमध्ये कुठेतरी थोडी कमी होत चाललेली हे बघून थोडस विषण्ण होतं मन आणि अशा वेळी एवढ्या सुंदर भाषा ज्या इतर भाषांचा जन्म ज्या भाषेतून झाला त्या संस्कृत भाषेला अधिक चांगल्या रीतीने पुढे नेणं हे आपलं सर्वांचं काम आहे खरं म्हणजे काही कदाचित तरुण पिढीला असं वाटत असतं की संस्कृत म्हणजे केवळ भाषा आहे आणि भाषेतच त्यात संस्कृत शिकता येतं पण माझ्यासारखा एक विद्यार्थी जो विज्ञान शिकला आणि संशोधन करताना नंतर जाणवलं की इवन विज्ञानामध्ये सुद्धा संस्कृत भाषेचा अंतर्भाव होणं गरजेचं आहे कारण कितीतरी विज्ञानाशी समर्पित असलेल्या गोष्टी या संस्कृत भाषेत आहेत आणि त्या विद्यार्थ्यांपर्यंत पोचत नाहीत आणि त्यासाठी त्यासाठी संस्कृत भाषा ही प्रत्येक शाखेमध्ये कशी महत्वाची आहे आणि एवढं मोठं भांडार आणि संपत्ती या संस्कृत भाषेत दडून आहे आणि हे पुढच्या पिढीसाठी हे आपण काम करणं गरजेचं आहे आणि त्या दृष्टीनं आपलं संस्कृत विभाग गेली कित्येक वर्ष प्रयत्न करते आहे आणि आज या संस्कृत विभागातील काही माजी शिक्षकगण मला दिसत आहेत त्यांचंही मी स्वागत करतो आणि अशा पद्धतीनं संस्कृत विभागातर्फे जेवढे काही चांगले उपक्रम करता येतील ते मला सांगा मुंबई विद्यापीठाचा कुलगुरू म्हणून संस्कृत भाषेला किंवा संस्कृत भाषेच्या प्रचाराला अधिक प्रोत्साहन देणं हे माझं कर्तव्य राहील आणि आपण सर्वजण जे करत आहात ते कार्य असंच पुढे न्या आणि परत एकदा संस्कृत विभागाच्या प्रमुख म्हणून ताजने मॅडम त्यांचे सर्व सहकारी आणि आजी माजी विद्यार्थीगण शिक्षकगण तुम्हा सर्वांचं मी आभार व्यक्त करतो आणि इथे थांबतो जय तू संस्कृतम जय तू भारतम थँक्यू धन्यवाद सर धन्यवादाः महोदयाः भवतः शब्दाः अस्माकं कृते आनन्ददायकाः स्फूर्तिदायकाः एव अधुना अहम् अधुना मुंबई विद्यापीठस्य मानवीयशाखायाः अधिष्ठातारः माननीयाः डॉक्टर राजेश खरात महोदयाः अत्र उपस्थिताः महोदयस्य परिचयं दातुम् अहं विभागस्य मान्यां सहायिका प्राध्यापिकां डॉक्टर माधवी नरसाय महोदयां प्रार्थये डॉक्टर माधवी नरसाय महोदया
नमो नमः। ध्वनिः श्रूयते वा? आम् आम् श्रूयते। एतत् मम आनन्दविषयः यत् अस्माकम् अधिष्ठातारः अस्मासु समुपस्थिताः। अधिष्ठातारः अस्ति प्राध्यापक डाक्टर् राजेश खरात महोदयः। अन्ताराष्ट्रियराजनीतिः इति एषा अत्र भवतां चिन्तनविषयः। अधिष्ठातृपदस्य स्वीकारात् प्राक् अत्र भवतः जे एन् यू मध्ये दक्षिण एशियायी क्षेत्रस्य प्राध्यापकाः तथैव विभागाध्यक्षाः आसन्। भूतपूर्वराष्ट्रपतिः श्री प्रणव मुखर्जी महोदयः नेपाले गते सति अत्र भवान् तेषां मण्डलस्य एकः सदस्यः आसन्। प्रधानमंत्री महोदयः यदा भूतान राष्ट्रे गते सति तत्रापि अत्र भवतः समितेः सदस्याः आसन्। एवं क्यूबा, पेरू, वेनेजुएला इति राष्ट्राणि अपि अभ्यासार्थं भवन्तः गताः आसन्। अत्र भवन्तः पञ्च पुस्तकानि तथैव नैके शोधपत्राणि प्रसिद्धानि। कोऽपि विषयः भवतु, तस्य समूलम् अध्ययनं भवितुम् अर्हति इति अत्र भवन्तः प्रवृत्तिः। अतः यदा काश्चन समित्यः कार्यं कुर्वन्ति तदा मूलगामिनी विचारान् कर्तुम् अर्हति इति मम निरीक्षणम्। शिक्षकवर्गस्य कृते ते सहज उपलब्धाः सन्ति, तेषां समस्याः निवारणम् अल्पे समये ते कुर्वन्ति इति अस्माभिः दृष्टम् एव। अत्र भवन्तः अस्मासु समुपस्थिताः, एतत् अर्थं धन्यवादान् अर्पयामि। अग्रिमकार्यक्रमस्य सूत्रे अजयः हस्ते ध्वनिशेखकं स्थापयामि। धन्यवादाः। अहं डॉक्टर राजेश खरात, हेलो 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 यस यस ध्वनि। अधुना अस्माकं उद्बोधनं कर्तुम् अहं माननीयान् डॉक्टर राजेश खरात महोदयान् सम्प्रार्थये। थैंक यू। हाँ यस बोला। सॉरी मला संस्कृत मधून बोलता येणार नाही पण समजतं। नाही तुम्ही मराठी इंग्रजी कुठल्याही भाषेतन बोललात तरी चालेल, त्याला काही हरकत नाही। थैंक यू परत एकदा आणि सगळ्यांना नमस्कार। आजच्या कार्यक्रमाचे अध्यक्ष आपले माननीय कुलगुरु महोदय प्राध्यापक सुहास पेडणेकर सर, संस्कृत विभागाचे विभाग प्रमुख सुचित्रा मॅडम आणि त्यांचे सहकारी, सगळ्यांची नावं घेणार आणि आपल्या आजच्या कार्यक्रमाचे प्रमुख वक्ते श्री बेडसगावकर सर, या सगळ्यांना पुन्हा एकदा नमस्कार। विद्यापीठाचा एकरी म्हणून जास्त मी काही बोलणार नाही, परंतु आपल्याला संस्कृत भाषा संस्कृत विभाग मुंबई विद्यापीठाच्या बाहेर कसा घेऊन जाता येईल याबाबत मला दोन तीन शब्द सांगता येईल। कारण आपण प्रत्येक वेळेस बघितलं मुंबई विद्यापीठ हे आपल्या मुंबई विद्यापीठ किंवा महाराष्ट्र किंवा फार झालं तर पुणे किंवा खाली पुण्याच्या खाली वाई सातारच्या अलीकडे इथपर्यंत आपली पोच असते किंवा तिथपर्यंत आपला दायरा असतो। तो आता दायरा तोडून आपण या निमित्तानं ही जी संस्कृतची जी व्याख्यानमाला आहे ही ह्याच्या पलीकडे जाऊन आपल्याला घेणं, म्हणून मला असं वाटतं की संस्कृत केवळ भारतामध्ये नाही तर भारताच्या बाहेर देखील बऱ्याचशा वेळा शिकली जाते, शिकवली जाते। आणि संस्कृत भाषा नाही तर ती संस्कृती आहे, तर त्या जी संस्कृती जी भारताच्या बाहेर आहे, विशेष म्हणजे आसावरी बापट मॅडम म्यानमारमध्ये आहे, त्यांच्या शेजारील जी राष्ट्र आहेत कंबोडिया किंवा लाओस आहे, व्हिएतनाम आहे, मलेशिया, या ठिकाणी जी संस्कृत बोलली जाते किंवा विशेष करून इंडोनेशिया, बाली जो हा प्रांत आहे इंडोनेशियाला, तिथे रामायण महाभारत वगैरे सगळं शिकवलं जातं आणि याचा सगळा हा जो बेस आहे तो हा संस्कृत मधून बेस आहे। तर त्यांच्याबरोबर आपण कुठेतरी कनेक्ट होणं फार आवश्यक आहे आणि यासाठी आपल्याला ही मुहूर्त मेढ म्हणून येणारं जे 2021 साल, 2020 तर गेलं ऑलमोस्ट डिसेंबरपर्यंत अशीच अवस्था असेल, परंतु आभासी पद्धतीनं का होईना या लोकांवर जर का आत्तापासून जर का आपण
संबंध प्रस्थापित झाले तर पुढच्या 21 सालापासून आपण नव्यानं काहीतरी इंटरनॅशनल कोलॅबोरेशन आपण त्याच्याबरोबर करू, संस्कृती आपली इकडची जी संस्कृत आहे ती तिकडच्या संस्कृतीपर्यंत घेऊन जाता येईल. विशेष म्हणजे तिथले जे देवदेविका वगैरे जे आहेत तिथे मी पाहिलं की गणपतीला एक 4 ते 5 सोंड आहेत कुठे ह्याला थायलंडमध्ये, थायलंड आणि लाओसच्या बॉर्डरला एक जे ठिकाण आहे तिकडे, किंवा मलेशियाला जर काय गेलं तर बुद्धाला 10 तोंड आहेत रावणासारखे. हे जे संस्करण जे आहे रामायण किंवा महाभारताचं हे सगळं संस्कृत मधून तिकडे गेलेलं आहे पुढे, कदाचित पाली लिपी पण असेल. पण ह्या सगळ्या लोकांचा आपला संबंध प्रस्थापित करणं फार आवश्यक आहे, किंवा तशा प्रकारची एक सिरीज आपण डेव्हलप करूया ह्युमॅनिटीजच्या शाखेतर्फे, हे एक मला महत्वाचं सांगायचं आहे. दुसरी गोष्ट म्हणजे आपले विद्यापीठाचे जे चान्सलर आहेत त्यांना संस्कृत बद्दल फार प्रेम आहे, आणि गेले मला वाटतं 10 महिने झाले असतील ते इकडे आले असतील, परंतु त्यांना मला वाटतं कुठे इन्वॉल्व्ह केले गेलेले नाही. त्यांना जर का तुम्ही आपल्या संस्कृत डिपार्टमेंटमध्ये विभागामध्ये त्यांना प्रमुख पाहुणे किंवा त्यांना कुठल्याही परिस्थितीमध्ये इन्वॉल्व्ह जर का केलं, कारण ते बेसिकली ते हाडाचे शिक्षक आहेत आणि शिक्षक आणि संस्कृत त्यांचं उत्तम आहे आणि फार फार प्रेम आहे. जसं आपल्याकडे मराठी लोकांना मराठीचं फार प्रेम असतं, त्याच्यापेक्षा जास्त त्यांना संस्कृतचं प्रेम आहे. जेव्हा त्यांची मातृभाषा ही खडी बोली उत्तराखंडची आहे, हिंदी पण नाहीये प्रॉपर, तर अशा अनेक कार्यक्रमातून ते त्यांचं संस्कृतचं प्रेम व्यक्त करत असतं. तर आपण पुढची संधी सोडू नये आणि त्यांना कुठेतरी इन्वॉल्व्ह करून संस्कृत भाषेचा उत्कर्षासाठी त्यांचा जेवढा जेवढा आशीर्वाद घेता येईल तेवढा घ्यावा असं मला वाटतं. एवढेच 2 शब्द या निमित्ताने मी बोलू शकतो आणि पुन्हा एकदा संस्कृत विभागाचे धन्यवाद मला इथे बोलण्यास भाग पडलं किंवा बोलवलं. थँक्यू. धन्यवादाः डॉक्टर राजेश खरात महोदयः. भवतः विचारानुसारं वयम् अवश्यं प्रयत्नं करिष्यामः. धन्यवादाः. प्रमुखातिथिभाषणं श्रोतुं वयं सर्वे अधुना उत्सुकाः. अद्य कार्यक्रमस्य प्रमुखातिथिपदं भूषयन्ति माननीयाः शिरीष भेडसगावकर महोदयाः. प्रमुखातिथिपरिचयं दातुं पुनरेकवारम् अहं विभागस्य मान्यां सहायिका प्राध्यापिकां डॉक्टर माधवी नरसाय महोदयां प्रार्थये. डॉक्टर माधवी नरसाय महोदया. एतद् अस्माकम् अहो भाग्यं यत् अस्माकं सकाशे ये महाभागाः अतिथिपदम् अलङ्कुर्वाणः ते शिरीष भेडसगावकर महोदयाः संस्कृत भारत्याः अखिल भारतीय प्रचार प्रमुखाः आसन् सन्ति. गतद्वादशवर्षेभ्यः ते एतत् राष्ट्रियकार्यं कुर्वन्ति. संस्कृतं संस्कृतेन भाष्यम् इति अत्र भवता मनीषा. भाष्यते अनया इति भाषा. यदि भाषायाः सम्भाषणरूपेण लेखनरूपेण श्रवणरूपेण वा प्रयोगः न भवेत् तर्हि सा भाषा न जीवति. एतादृशी अवस्था संस्कृतस्य अभवत्, किन्तु संस्कृतभारत्याः अविरतप्रयत्नेन एतत् चित्रं परिवर्तितम् अस्मिन् चित्रे शिरीषमहोदयानां बृहत् योगदानम् अस्ति. शैक्षणिकदृष्ट्या अत्र भवन्तः बीकाम् पदवीधारिणः एवं संस्कृतस्य फार्मल् शिक्षणं नास्ति. संस्कृतभारत्याः सम्भाषणवर्गे अत्र भवद्भिः संस्कृताध्ययनं कृतम्. अविरतप्रयत्नैः अत्र भवन्तः धाराप्रवाहरूपेण संस्कृतं वक्तुं शक्नुवन्ति. अस्माकं छात्राणां कृते एतादृशः आदर्शः भवितुमर्हति इति नास्ति शङ्कालेशः. अत्र भवन्तः अतिथिरूपेण अस्मासु समुपस्थितः इति अस्माकं महद्भाग्यम् एव. धन्यवादः. धन्यवादाः माधवी महोदया. अधुना अहं शिरीष भेडसगावकर. एकनिमिषम् अजय. अधुना अस्माकं सह कविकुलगुरु कालिदास विद्यापीठस्य कुलगुरु महोदयः श्रीनिवास वरखडे महोदयः अपि आगतवन्तः. तेषामपि संस्कृतदिनस्य शुभकामना अहं दास्यामि. धन्यवाद महोदय, भवान् अत्र आगतवान्, अस्माकम् उत्साहं वर्धितवन्तः. धन्यवादः.
अग्रे गच्छतु। शिरीष भेडसगावकर महोदय भवान् अस्माकम् उद्बोधनं करोतु। नमस्कारः सर्वेभ्यः। मान्य अध्यक्ष अस्माकं कार्यक्रमस्य अध्यक्षः मान्य कुलगुरु श्री सुहाज पेडनेकर महोदयः, संस्कृत विभागस्य प्राध्यापकः मान्यवर श्री वरखेड़ी महोदयः, अन्य मान्यवरः प्राध्यापकः तथैव भगिन्यः बान्धवाश्च। अहम् अद्य भाषणस्य आरम्भं अस्माकं प्रधानमंत्री महोदयस्य ट्वीट वचनैः करोमि। संस्कृत दिननिमित्तं सामान्यतः प्रतिवर्षं अस्माकं प्रधानमंत्री महोदयः नरेन्द्र मोदी वर्यः गत 5-6 वर्षेभ्यः प्रतिवर्षं सः ट्वीट करोति। अद्यापि प्रातः सः ट्वीट कृतवान्। अतीव समीचीनाः शब्दाः, अतः तान् शब्दान् अहं पठामि। महोदयः लिखति, अद्य संस्कृतदिवसे ये संस्कृतभाषां पठन्ति तथा च जनेषु तस्याः प्रचारार्थं प्रयासं कुर्वन्ति तान् सर्वान् प्रणमामि। संस्कृतभाषा सुंदरी भाषा अस्ति, किंच सहस्रशः वर्षेभ्यः अस्माकं श्रेष्ठायाः संस्कृत्याः भागभूता अस्ति। आगामिषु वर्षेषु संस्कृतभाषायाः लोकप्रियता निरन्तरम् अभिवर्धताम्। महोदयस्य शब्दाः अर्थपूर्णाः। सः न जाने अहं सः बहुवारं गुरून् शिक्षकान् प्रणामं कृतवान्, परन्तु क्वचित् छात्रान् अपि प्रणामं कृतवान् इति बहुधा संस्कृतछात्राणामेव भाग्यम् इति मन्य। संस्कृतभाषा तु सुन्दरी अस्ति इति वयं सर्वे जानीमः, भाषासु मुख्या मधुरा इति तस्याः वर्णनं वयं सर्वे जानीमः। सः इतोपि एकं कथयति यत् सहस्रशः वर्षेभ्यः अस्माकं श्रेष्ठायाः संस्कृत्याः एषा भागभूता अस्ति। संस्कृतिः संस्कृताश्रिता इति कथ्यते, अतः अस्माकं संस्कृत्याः एषा भाषा अस्ति इति अपि एकः महत्त्वपूर्णः विषयः। आगामिषु वर्षेषु संस्कृतभाषायाः लोकप्रियता अभिवर्धताम् इति केवलं शुभेच्छाः न सन्ति, यतोहि इदम् इदानीम् एव या नूतनशिक्षणनीति केन्द्रसर्वकारेण प्रकाशिता तस्यां शिक्षणनीत्याम् अपि संस्कृतस्य शिक्षणं संस्कृतविषये यत्किमपि तत्र लिखितमस्ति तद् यदि वयं पश्यामः तर्हि आगामिषु कालेषु संस्कृतं भारते कथं भवितुम् अर्हति, तस्याः यद् उचितं स्थानं संस्कृतभाषा कथं प्राप्नुयात्, तदर्थम् उत्तमाः प्रयासाः भविष्यन्ति इति दृश्यते। अहं तद्विषये अधिकं वर्णनम् अकृत्वा साक्षात् तत्रैव संस्कृतनीत्याम् एव ये शब्दाः सन्ति तान् शब्दान् अपि कांश्चन शब्दान् अहं पठितुम् इच्छामि। यथा 22 अध्याये 15 यः बिन्दुः अस्ति तत्र संस्कृतनीत्याम् एवं कथितम् अस्ति यत् संस्कृत भाषा के बृहत् एवं महत्वपूर्ण योगदान तथा विभिन्न विधाओं एवं विषयों के साहित्य सांस्कृतिक महत्व वैज्ञानिक प्रकृति के चलते संस्कृत को केवल पाठशालाओं और विश्वविद्यालयों तक सीमित न रखते हुए इसे मुख्य धारा में लाया जाए। संस्कृत केवलं संस्कृत विभागे बद्धा न भवेत्। संस्कृतं अधुना यथा अस्माकं कुलगुरु महोदयः उक्तवान्
संस्कृतं विश्वविद्यालयस्य अपि सर्वेषु विभागेषु संस्कृतभाषा भवितुम् अर्हति। न केवलं विश्वविद्यालये, समाजे अपि सर्वेषु क्षेत्रेषु संस्कृतं भवेत्। एतदर्थं एषा शिक्षणनीति कथयति, प्रयत्नं कर्तुम् इच्छति। अग्रे सः तस्यां तस्मिन्नेव बिन्दौ अग्रे लिखितमस्ति, समकालीन तथा प्रासंगिक विषयों जैसे गणित, खगोलशास्त्र, दर्शनशास्त्र, नाटक विधि विधा, योग आदि से जोड़ा जाएगा। संस्कृतम के सर्वेषु विभागेषु सर्वेषु विषयेषु भवितुमर्हति तथा संस्कृतस्य अध्ययनं भविष्यति इति अस्यां नित्यां लिखितमस्ति। संस्कृत शिक्षकों का बड़ी मात्रा में निर्माण किया जाएगा इति एव इति अपि तत्र लिखितमस्ति। यत् अधुना बहुत्र वयं पश्यामः नैकासु शालासु संस्कृतम् इति विषयः नास्ति एव, संस्कृत शिक्षकाणां अपि महता प्रमाणेन न्यूनता अस्ति। अतः संस्कृत शिक्षकाणां निर्माणम् इति अपि एकं महत्वपूर्णं कार्यं, तद्विषये अपि स्पष्टतया अत्र उल्लिखितमस्ति। इतोपि चतुर्थे अध्याये एकः सप्तदशतमः बिन्दुः अस्ति, सः अपि महत्वपूर्णः इति मन्यः। तत्र लिखिताः केचन शब्दाः, तत्र एवं लिखितमस्ति यत् संस्कृत संविधान की आठवीं अनुसूची में वर्णित एक महत्वपूर्ण आधुनिक भाषा होते हुए भी अत्र संस्कृत भाषायाः आधुनिक भाषा इति उल्लेखः कृतः अस्ति। संस्कृतं प्राचीनम् इति वयं सर्वदा वदामः, अहं मन्ये अधुना वयं तद् विस्मरामः। संस्कृतं वर्तमानकालीना भाषा, न केवलं वर्तमानकालीना, संस्कृतं भविष्यकालीनी भाषा अपि अस्ति इति अस्माभिः अवगन्तव्यम्। अतः तद्विषये अत्र बहु उत्तमः सम्यक् उल्लेखः कृतः अस्ति। तथैव तत्रैव विज्ञानं, गणितं, विविधकलाविषयाः एतेषाम् उल्लेखं कृत्वा संस्कृतभाषायां ज्ञान के विशाल खजाने हैं, ऐसा लिखा है। और इस खजानों का अध्ययन हो, संशोधन हो, इसलिए प्रयास किया जाएगा उच्चतर शिक्षणों में, ऐसा भी यहां उल्लेख किया है। आगे चलकर यह भी लिखा है कि इस अध्ययन को आनंददायी बनाने के लिए सरल मानक संस्कृत में लिखा जा सकता है। संस्कृत भाषायाः अध्ययनम् इत्युक्ते बहुवारं छात्राणां शिरोवेदना इति छात्राः वदन्ति। तस्य मुख्यं कारणम् आदौ एव वयम् आरम्भे व्याकरणम् एव पाठयामः, कण्ठस्थीकरणं पाठयामः, विविधानि सूत्राणि वदामः, नियमान् वदामः। तेन कारणेन संस्कृतं कठिनम् इति कदाचित् जनानां धारणा भवति। संस्कृतम् अभिजात भाषा अस्ति इति तु सत्यमेव, संस्कृतस्य भाषा वैभवं तु अवर्णनीयम्। परन्तु आरम्भे संस्कृतं सरलं पाठनीयं, तथैव सरलमानक संस्कृतम् इति यः लेखः निर्मितः अस्ति सर्वकारेण राष्ट्रियसंस्कृतसंस्थानद्वारा, तस्मिन् लेखे संस्कृतम् आरम्भे सरलतया कथं पाठनीयम्, आरम्भे सरलं भवेत्, संस्कृत विषये छात्राणां भयं न भवेत्, संस्कृतपठनम् इति आनन्ददायी भवेत् इति अत्र उल्लेखः कृतः अस्ति। अहं मन्ये सः अपि अतीव महत्वपूर्णः उल्लेखः अस्ति। अतः सरलतया संस्कृतपठनं, सरलतया संस्कृतस्य अध्ययनम् इति महत्वपूर्णः विषयः। संस्कृत उच्चतरशिक्षा में सभी स्तरों पर एक समृद्ध विकल्प के रूप में संस्कृत को लाया जाएगा इति अपि लिखितमस्ति। अतः संस्कृतस्य अध्ययनं, संस्कृतस्य शिक्षणं छात्राणां कृते, शिक्षकाणां कृते अपि आनन्ददायकं भवेत्। तदर्थम् अहं मन्ये एषः यः प्रयासः अत्र लिखितः यत् अधुनिक नूतन शिक्षण नीत्यां
अहं मन्ये तेन कारणेन एव नरेन्द्र मोदी महोदय अस्माकं प्रधानमंत्री तस्य ट्वीट मध्ये एवं लिखितवान् स्यात् यत् आगामीषु वर्षेषु संस्कृत भाषायाः लोकप्रियता नितराम् अभिवर्धताम् एवं भवेत्। अतः संस्कृतं सर्वेषां भवेत्, संस्कृतं सर्वत्र भवेत् इति भूमिकां स्वीकृत्य अस्माभिः संस्कृत जनैः प्रयत्नाः विधातव्याः। अहम् अत्र एकम् उल्लेखं कर्तुम् इच्छामि। अधुना यस्यां परिस्थित्यां वयं सर्वे स्मः, येन कारणेन तन्त्रांशमाध्यमेन अस्माकम् एषः कार्यक्रमः जायमानः अस्ति, एषा परिस्थितिः कश्चित् विचित्रा परिस्थितिः अस्ति। वयं सर्वे कोरोना युद्धे युद्धरताः स्मः, जनानां मनस्थितिः अपि बहु विचित्रा जाता अस्ति। जनाः सम्मिश्र भावनया वर्तमान काले सन्ति। एकस्मिन् पक्षे आनन्दः अपि अस्ति यत् एतादृशी संस्कृताय अनुकूला एतादृशी नीति अधुना अस्माकं पुरतः आगतः अस्ति इति अतीव आनन्दस्य विषयः। आनन्दस्य एषः अपि विषयः अस्ति यत् गत पञ्चशतकेभ्यः वयं यस्य प्रतीक्षां कुर्वन्तः आस्म सः रामजन्मभूमौ प्रभु रामचन्द्रस्य मन्दिरम् अधुना भविष्यमाणमस्ति। अतीव आनन्दस्य विषयः अस्ति, सर्वेषां महता प्रमाणेन सर्वेषां मनसि उत्साहः अस्ति, आनन्दः अपि अस्ति। एकपक्षे रामस्य महत्त्वं, रामस्य प्रभु रामचन्द्रस्य तथा रामकथायाः महत्त्वं वयं तु सर्वे जानीमः एव, यतोहि संस्कृतजनाः तु जानन्ति यत् संस्कृतभाषायाः न केवलं संस्कृतभाषायाः अपि तु विश्वस्यापि सर्वासु भाषासु प्रथमः आद्यकविः महर्षिवाल्मीकिः संस्कृतभाषया एव रामचरितं लिखितवान्। तद् रामचरितम् अधुना न केवलं भारते, विश्वे अपि सर्वत्र सर्वेषां जनानां पर्यन्तम् एकं प्रभु रामचन्द्रस्य जीवनम् एकम् आदर्शभूतं जीवनम् इति सर्वेषां पर्यन्तं सर्वेषां मनसि अस्ति इति वयं सर्वे जानीमः एव। अतः तद्विषये प्रभु मन्दिरं जायमानम् अस्ति इति अस्माकं सर्वेषाम् आनन्दस्य विषयः। अतः एकपक्षे एषा आनन्दभावना अपि मनसि अस्ति, तथैव अपरस्मिन् पक्षे वयं काचित् असहायावस्था अपि अस्ति। करोना युद्धरते वयं स्मः सर्वे, अतः अस्मिन् प्रसङ्गे अग्रे किं भविष्यति, किं न ज्ञायते, किमपि न ज्ञायते, काचित् असहायावस्था, किञ्चित् भयमपि, किं भविष्यति। तेन कारणेन यथा जनानां मनसि भयमस्ति तथैव मानसिक असन्तुलनमपि अस्ति। सर्वत्र बन्धनं बन्धनं बन्धनं, मुखमपि बन्धनीयं, बालकाः अपि गृहे अधुना सन्ति, तानपि पितरौ बहिर्न प्रेषयन्ति क्रीडनार्थं, ते अपि बद्धाः गृहे। तेन कारणेन बालानां यथा उद्दण्डता जाता अस्ति, मानसिक असन्तुलनमपि, मनस्स्वास्थ्यं कथं रक्षणीयम् इति जनानां पुरतः कश्चन महान् प्रश्नः अस्ति। इदमिदानीमेव कश्चन जनः एकः मां दूरभाषं कृतवान्, अहं गीतां पठितुम् इच्छामि। अहं पृष्टवान् किमर्थं गीतां पठितुम् इच्छति, सः उक्तवान् अहं स्थितप्रज्ञः भवितुम् इच्छामि। भगवद्गीतायां स्थितप्रज्ञेन कथं भवितव्यम् इति वर्णनमस्ति, अहं गीतां पठितुम्। कारणम् अधुना याः समस्याः सन्ति, ये क्लेशाः सन्ति नैकेषु गृहेषु, आर्थिकक्लेशाः सन्ति, मानसिकक्लेशाः सन्ति, भिन्नभिन्नक्लेशाः सन्ति, अतः एतत् सर्वं कथं मनसः सन्तुलनं करणीयम् इति महान् प्रश्नः मम पुरतः अस्ति, अतः अहं गीतां पठितुम् इच्छामि इति सः मम उक्तवान्। कदाचित् अहं मन्ये गतसप्ताहे एव वा दश पञ्चदशदिनात् प्राक् अस्माभिः वार्ता अपि पठिता अस्ति यत् अमेरिकादेशे काचित् तत्रस्थ सांसद् तुलसी गैम्बार्ड् तत्रस्थछात्रान् बोधितवती यत् करोना आपत् प्रसङ्गे
मनसः सन्तुलनं कर्तुं भवन्तः भगवद्गीतां पठन्तु। गीतायाः प्रति जनानां महता प्रमाणेन आकर्षणं। भगवद्गीतायाः महत्त्वं तु वयं सर्वे जानीमः एव, परन्तु अधुना वर्तमानप्रसङ्गे भगवद्गीतां प्रति जनाः महता प्रमाणेन आकृष्टाः सन्ति, न केवलं गीतां, योगस्यापि तथैव। योगदिनं तु विश्वे सर्वेषु देशेषु आचर्यते। तत्र तदैव वार्ता आसीत् यत् नेदरलैंड देशे तत्र सैन्यदले योग इति विषयः अनिवार्यः कृतः अस्ति। अस्मिन् वर्षे योगदिने तस्मिन् देशे सैन्यदलेन योगासनस्य प्रात्यक्षिकाणि कृतानि। अतः जनाः योगमपि इच्छन्ति। बहुत्र अधुना गृहेषु अपि वयं प्रातः जनाः योगासनं कुर्वन्ति, प्राणायामं कुर्वन्ति इति पश्यन्तः सन्ति। आयुर्वेदमपि जनाः इच्छन्ति। अधुना दिनचर्या कथं भवेत्, ऋतुचर्या कथं भवेत्, आयुर्वेदे किं लिखितमस्ति, भारतीयजीवनपद्धतिः कीदृशी अस्ति, एतेषु सर्वेषु विषयेषु जनानां महता प्रमाणेन आकर्षणं जायमानम्। भगवद्गीता विषये तु वयं सर्वे जानीमः यत् गीतायाम् अर्जुनस्य यः प्रश्नः, अस्माकमपि सः एव प्रश्नः अधुना बहूनाम् अस्ति। अर्जुनः तु पृच्छति कृष्णं, चञ्चलं कृष्णं प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। वायोः यथा निग्रहणं दुष्करं, तथैव मनसः निग्रहणमपि दुष्करम्। अतः चञ्चलं मनः, तस्य निग्रहणम् अहं कथं करोमि? श्रीकृष्णः उत्तरं ददाति, सः स्वीकरोति, अङ्गीकरोति, असंशयं महाभा मनोदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च। अभ्यासेन वैराग्येन, अभ्यासः कथं करणीयः तद्विषये अपि श्रीकृष्णः गीतायां विस्तरेण वदति। अभ्यासः कथं करणीयः, मनसः सन्तुलनस्य अभ्यासः, तदर्थं सः वदति, शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रीतं नात्य नीचं शैलाजिन पुरुषोत्तमम्। आसनं कथं भवेत्, तस्य स्वरूपं कथं भवेत्, तत्र किं किं स्थापयामः, शैलाजिन पुरुषोत्तमं प्रथमं कुश तृणः, अनन्तरम् अजिनम्, अनन्तरं वस्त्रम्, एवम् आसनं भवेत्, एवं सूक्ष्मं वर्णनं सः करोति। समं कायशिरो ग्रीवं धारयन् जलं स्थिरं सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चान् अवलोकयन्। एवं भवान् शिरः कथम् उपवेशनं, कथं दृष्टिः भवेत्, एवं सम्यक् यदि प्रतिदिनं भवान् अभ्यासं करोति, तर्हि निश्चयेन भवान् शनैश्शनैः मनसः सन्तुलनं कर्तुं शक्नोति। एवं भगवद्गीतायां श्रीकृष्णः अभ्यासः कथं करणीयः तद्विषये वदति। वैराग्यविषये अपि सः तथैव कथयति, यत् कामयेश क्रोधयेश रजोगुणसमुद्भवः महाशनो महापाप्मा विध्येनमिह वैरिणम्। कामः तथा क्रोधः एतौ शत्रु, तयोः नाशः करणीयः। सः वदति एतौ परिपन्थिनौ, एतौ लुण्ठकौ स्तः, एतेषां हननं भवान् करोतु, जय शत्रुं महाबाहो कामरूपं दुरासनं। एतं शत्रुं भवान् तस्य हननं करोतु इति सः कथयति। एवं कथं करणीयं तदर्थम्? अस्माकं यदि एतादृशं भवान् न करोति अभ्यासं, मन वैराग्यं न प्राप्नोति, कामविषये मनसः नियन्त्रणं न करोति, तर्हि कीदृशी अवस्था भवेत्? सः कथयति तस्य सोपानसरणीमेव सा कथयति कथं नाशः भवति। सा कथयति, ध्यायते विषयान् सङ्गस्तेषु उपजायते, सङ्गात् संजायते कामः, कामात् क्रोधोऽभिजायते, क्रोधात् भवति सम्मोह, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् विनाशः। कामात् क्रोधः जायते, क्रोधात् सम्मोह, कः अहं न ज्ञायते, किं कुर्वन् अस्मि न ज्ञायते, सम्मोहात् स्मृतिभ्रंशात् बुद्धिनाश, यस्य बुद्धिः नश्यति तस्य सर्वं जीवनमेव नश्यति, सः दुःखे पतति।
अतः कथं करणीयम्, अतः तदर्थम अस्माकं आचारः कथं भवेत्, अस्माकं कर्म कथं भवेत् कथयति। कर्म तो करणीयम्, कर्म विना भवान् एकक्षणमपि स्थातुं न शक्नोति। अतः कर्मणि एव तव अधिकारः, कर्मण्येव अधिकारस्ते, मा फलेषु कदाचन मा कर्मफल हेतुर् भूमाते संगोस्तव कर्म। अतः कर्मणि एव तव अधिकारः, कर्म करणीयम्, भवान् कर्म एव कर्तुं शक्नोति, परन्तु फल विषये भवतः अधीनं नास्ति, कारणं नैकाः शक्तयः तत्र कार्यं कुर्वन्ति, अतः केवलं भवतः अधीने फलं नास्ति। अतः फल विषये न चिन्तयतु, कर्तव्य कर्म करो, तदर्थं भवान् कर्म विहीनः अपि न भवतु, दुष्कर्म करणीयम् इति अपि न चिन्तयतु, कर्तव्यं इति सावत् युद्धस्व युद्धं करणीयं भवेदेव, भवता विहितकर्मम्, अतः युद्धं तु भवता करणीयमेव, परन्तु युद्धं कथं करोतु, युद्धस्व युद्धस्व विगतज्वरः, विगतज्वरः भूत्वा भवान् एवं सा कथय इत्युक्ते अस्माकं मनसि आवेगः न भवेत्, कर्तव्यरूपेण शान्तमनसा, यथा वयं युद्धं तु अर्जुनस्य युद्धं रणाङ्गणे आसीत्, अस्माकम् अपि प्रतिदिनं प्रतिक्षणं युद्धम्, अतः अस्मिन् युद्धे अपि अस्माकं कथं व्यवहरणं, ये अर्जुनस्य प्रश्नाः आसन् अस्माकमपि ते एव प्रश्नाः अधुना सन्, अतः एतेषां प्रश्नानां सम्यक् उत्तराणि भगवद्गीतायां भगवता श्रीकृष्णेन दत्तानि सन्ति, अस्माकं नैकेषु दर्शनेषु नैकेषु तत्वज्ञानेषु तत्वज्ञानग्रन्थेषु एतेषां प्रश्नानां समाधानम् अधुना वर्तते, एतेषां ग्रन्थानां जनाः अध्ययनं कर्तुम् इच्छन्ति, योगस्यापि तथैव, जनाः योगासनानि कुर्वन्ति प्राणायामं कुर्वन्ति, परन्तु प्राणायाम योगासनं प्राणायामम् एतेषां ग्रन्थाः तु सर्वे संस्कृतेनैव सन्ति, ये सम्यक् अध्येतुम् इच्छन्ति, तद्विषये पठितुम् इच्छन्ति, पातञ्जलयोगदर्शनं इति तु योगशास्त्रस्य ग्रन्थाः, वयं सर्वे कदाचित् वयं संस्कृतजनाः तान् ग्रन्थान् जानीमः, वस्तुतः आसनं वा प्राणायामः अष्टाङ्गयोगस्य अग्रिमं सोपानम्, आरम्भे तु यमाः सन्ति, यम नियम आसन, यमाः सन्ति नियमाः सन्ति, अनन्तरम् आसनः आसनम्, अनन्तरं प्राणायामः, अन्ते समाधि, आनन्दस्थितिः तु अन्ते, समाधिस्थितिः तु अन्ते अस्ति, परन्तु पूर्वं ये यमाः सन्ति नियमाः सन्ति तेषाम् आचरणं कथं करणीयं, जनाः अधुना ज्ञातुम् इच्छन्ति, यमाः के, अहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रह, एते यमाः, एतेषां विषये अपि जनानां मनसि शङ्काः भवन्ति, प्रश्नाः भवन्ति, अहिंसा, अहिंसा इत्युक्ते किम्, अधुना चीनदेशः आक्रमणं कुर्वन् अस्ति, अहिंसा पालनीया वा, किं करणीयं, तत्र सर्वभूतहिते रतः यद्भवति सा हिंसा अपि अहिंसा एव अस्ति, अतः एतेषां सूक्ष्मं चिन्तनं यद् अस्माकं ग्रन्थेषु अस्ति तत्त्वज्ञानेषु अस्ति, अधुना जनाः तद् इच्छन्ति, अतः एतेषां सम्यक् अध्ययनम् अस्माभिः करणीयं, वयं तु यथा यमाः सन्ति नियमेषु अपि शौच सन्तोष स्वाध्याय तपः ईश्वरप्रणिधानं, तत्र शौच इति विषये तु अधुना वयं सर्वत्र शृण्मः, दूरभाषां वयम् उन्नयामः प्रथमं तदेव श्रवणं भवति, यत् कथं स्वच्छता रक्षणीया, तत्र शौचविषये, शौचात् स्वाङ्गजुगुप्सा, परैः असंसर्ग, अधुना सोशल् डिस्टन्स् भवन्तः रक्षन्ति, तर्हि नियमेषु एतदेव कथितमस्ति, एतस्य सम्यक् अर्थः कः, एतस्य अस्माकं जीवने कथं वयम् आनेतुं शक्नुमः, वर्तमानसन्दर्भे एतत् कथं लाभाय अस्ति जनानां कृते, अतः युक्ताहारः युक्तविहार, युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःख, अतः एतादृशः युक्ताहारः युक्तविहारः कथं भवेत्, आयुर्वेदे यथा दिनचर्या कथिता अस्ति, ऋतुचर्या कथिता अस्ति, बहु किमपि भारतीयजीवनशैलीविषये कथितमस्ति, परन्तु एतादृशं यत् चिन्तनं तद् वर्तमानसन्दर्भे युगानुकूलं कृत्वा वर्तमानसन्दर्भे अस्माभिः तत्र किम् आनेतुं वयं शक्नुमः, कथं तद् आचरितुं शक्नुमः, अस्मिन् विषये
अहं मन्ये बहवः जनाः अधुना संस्कृतजनान् पृच्छन्ति. संस्कृतजनेभ्यः जनानाम् एषा अपेक्षा अस्ति, समाजस्य एषा अपेक्षा अस्ति यत् एतेषां विषये भवन्तः बोधयन्तु. भारतीयजीवनशैली का अस्ति, भारतीयसंस्कृत्यां वयं संस्कृति संस्कृते अस्ति इति वयं वदामः, तर्हि एषा भारतीयसंस्कृति भारतीयजीवनशैली कीदृशी अस्ति. अहं मन्ये संस्कृतजनानां वर्तमानप्रसङ्गे एतदेकं महत्त्वपूर्णं उत्तरदायित्वम् अस्ति यत् जनानां या अपेक्षा अस्ति अस्माभिः सा पूरणीया. अस्माकम् एतद् महत्त्वपूर्णं वर्तमानसन्दर्भे जनानां ये प्रश्नाः सन्ति तेषां सम्मुखीकरणम् अस्माभिः आवश्यकम्. अतः अस्मिन् सन्दर्भे संस्कृतजनाः संस्कृतछात्राः अवश्यम् अग्रे आगच्छेयुः, ते जनान् बोधयेयुः. जनाः पृच्छन्ति धर्मस्य कः अर्थः, चतुर्विधपुरुषार्थः इति अस्माकं जीवनलक्ष्यं भवेत् इति वयं वदामः. अस्माकम् आरम्भे विद्यापीठस्य संस्कृतगीतमपि संस्कृतेन अभवत्, तस्मिन् गीते अपि वयं धर्मम् आचरामः इति वयं वदामः. धर्मः इत्युक्ते किं, चतुर्विधपुरुषार्थेषु पुरुषार्थे अपि धर्म अर्थ काम मोक्ष इति कथितमस्ति. अर्थप्राप्तिः इति पुरुषार्थः एव, कामतृप्तिः अपि पुरुषार्थः. परन्तु अर्थप्राप्तिः भवेत् कामतृप्तिः भवेत्, परन्तु द्वयोः अपि अस्तित्वं धर्मस्य प्रकाशे भवति. तर्हि धर्म इत्युक्ते किं, यतो अभ्युदय निःश्रेयस सिद्धिः सधर्म इति अस्माकं शास्त्रेषु कथितमस्ति. तर्हि एषः अभ्युदयः एषः निःश्रेयसः एतस्य कः अर्थः, एतत् सर्वं जनाः अधुना अवगन्तुम् इच्छन्ति. अतः धारणाधर्म इत्याहुः सर्वेषां येन धारणा भवेत्. अतः धर्म इत्युक्ते कर्तव्यं. वयं समाज धर्मः इति वदामः, राजधर्मः, पुत्रधर्मः, छात्रधर्मः, शिक्षकधर्मः, एवं वयं वदामः. अतः धर्म इत्युक्ते यत् कर्तव्यं तस्य बोधनमपि अधुना आवश्यकम्. अस्मिन् आपत्प्रसङ्गे अहं मन्ये एतेषां बोधनं जनानां कर्तुं संस्कृतजनैः अग्रे आगन्तव्यम्. तदर्थं सर्वे संस्कृतजनाः अहं मन्ये सम्यक् संस्कृतस्य अध्ययनं कुर्युः. संस्कृतछात्राः तदर्थम् अग्रे आगच्छेयुः. संस्कृते बहु किमपि ज्ञानं, विज्ञानम्, अर्थशास्त्रं, पर्यावरणशास्त्रं बहु किमपि अस्ति इति वयं भाषणेषु वदामः. परन्तु अनेन ज्ञानेन पूर्वम् अस्माकं पूर्वजाः भारतं सुवर्णशालिनं कृतवन्तः, विश्वे सर्वश्रेष्ठं राष्ट्रं कृतवन्तः, विश्वस्य गुरुपदं भारतस्य आसीत्, भारते विश्वस्य गुरुपदे भारतराष्ट्रम् आसीत्. तादृशं स्थानं पुनः यदि अस्माभिः प्राप्तव्यं तर्हि ज्ञानम् आवश्यकम्. अधुनापि वर्तमानकाले अपि विश्वे यया कयापि भाषया ज्ञानं भवेत् तद्वयं स्वीकुर्मः. वयं तु अस्माकं प्रार्थना तु अस्ति एव, तद् भद्रं कर्णेभिः शृणुयामदेव, भद्रं पश्ये माक्षभिर्यजत्र, यत्र कुत्रापि ज्ञानं भवेत् अस्माकं कवाडं तदर्थम् उद्घाटितमेव. कयापि भाषया भवेत् तद्वयम् अवश्यं स्वीकुर्मः. परन्तु अस्माकं पूर्वजै यत् संस्कृतभाषायां लिखितमस्ति तत् किमर्थं त्यजामः? तत्तु न त्यजामः एव, परन्तु तस्य बोधनम् अधुना सर्वेषां नास्ति, तस्य विषये ज्ञानं सर्वेषां नास्ति. तद् ज्ञानं सर्वेषां भवेत् इति उत्तरदायित्वम् अस्माकं संस्कृतजनानाम् अस्ति. अतः अहं मन्ये एतत् ज्ञानं, येन ज्ञानेन अस्माकं पूर्वजः भारतं सुवर्णशालिनं राष्ट्रं कृतवन्तः, तद् ज्ञानम् अस्माभिः सम्यक् अवगत्य अग्रिमनूतनशिक्षणयोजनायां बहुविध अध्ययनम् अपि अस्ति. एकस्यां शाखायां केवलम् अध्ययनं करणीयं, तदा अन्यशाखायाः अध्ययनमपि छात्राः कर्तुं शक्नुयात् इति उत्तमः विचारः तत्र आगतः अस्ति. अतः संस्कृतं यः पठेत् सः विज्ञानमपि पठेत्, संस्कृतं यः पठेत् सः अर्थशास्त्रमपि पठेत्, संस्कृतं पठेत् सः व्यवस्थापनशास्त्रमपि पठेत्. कौटिल्यस्य अर्थशास्त्रं व्यवस्थापनशास्त्रस्य उत्तमः ग्रन्थः इति कथयन्ति. परन्तु तद् तेन ज्ञानेन पुनः अस्माकं वर्तमानसमस्यानां निराकरणं कृत्वा अस्माकं समाजः सुखी भवेत्. तदर्थं वयं कथं कुर्मः,
वयं सर्वे सुखिनस्सन्तु सर्वे सन्तु निरामयाः इति प्रार्थनां कुर्मः। परन्तु केवलं एते शब्दाः न भवेयुः, यदि एते शब्दाः साकारीकरणीयाः तदर्थं संस्कृतयुवकाः अग्रे आगच्छेयुः, संस्कृतछात्राः अग्रे आगच्छेयुः। अहं तदर्थम् अस्मिन् संस्कृतदिने संस्कृतसप्ताहे अग्रे सप्तदिनात्मकी अस्माकं व्याख्यानमाला अस्ति, तत्रापि संशोधनविषये एव वयं शृण्मः। अहं मन्ये तदर्थम् अस्माभिः काचित् सम्यक् दिक् अत्र अस्माभिः लभ्येत इति अहम् आशासे। सर्वे संस्कृतयुवकाः तदर्थं सिद्धाः सज्जाः भवेयुः। वर्तमानकाले या यद् दायित्वं तत् स्वीकर्तुं वयं सर्वे अस्माकं सर्वे तदर्थं सर्वेभ्यः शुभाशयान् दत्त्वा संस्कृतदिनस्य पुनरेकवारम् अभिनन्दनं कृत्वा अहं विरमामि। नमस्कारः। धन्यवादः महोदय। धन्यवादाः महोदयाः। भवतः शब्दाः संस्कृतरागिणां कृते आनन्ददायकाः मार्गदर्शकाः खलु? समाजे सर्वत्र संस्कृतं भवेत् इति विचारम् अग्रे नेतुम् अस्माकं विद्या विभागस्य प्राध्यापकाः तथा च छात्राः कटिबद्धाः। अधुना कार्यक्रमस्य अन्तिमः चरणः आगतः। अहम् आभारप्रदर्शनार्थं विभागस्य मान्यां सहायिका प्राध्यापिकां डॉक्टर शकुन्तला गावडे महोदयाः। नमो नमः सर्वेभ्यः। नमो नमः। अहम् अत्र विद्यालयस्य संस्कृतदिनस्य समाकार्यस्य धन्यवादम् उपस्थितः संस्कृतदिनसमारोहस्य साफल्यार्थं मुम्बैस्य कुपदं भूषयन्तं प्राध्यापक सुहास पेड्नेकर महोदयं प्रति संस्कृतविभागतः हार्दं कार्तज्ञं प्रकटीकुर्मः। महोदयेन संस्कृतभाषायाः प्रचारप्रसारार्थं प्रयत्नं करणीयम् इति सन्देशः प्रदत्तः, तदेव सूत्रम् अग्रे नयामः। महोदयः अत्र बोधपरवचांसि प्रकटितवान्, अतः वयं सर्वे महोदयं प्रति कृतज्ञः। समारोहेस्मिन् प्रमुखातिथिरूपेण समुपस्थितं माननीयं शिरीष भेडसगावकर महोदयं प्रति वयं सर्वे कृतज्ञः। महोदयस्य संस्कृतभाषायां प्रति प्रदीर्घकार्यम् अस्मत् कृते प्रेरणादायकम्। संस्कृतं प्राचीनम् इति सर्वे जानीमः, अपि तु सा आधुनिकी अपि इति न ज्ञायते। अतः संस्कृतपठनं पाठनं च आनन्ददायकं भवेत् इति द्रष्टव्यम्, भगवद्गीतायाः कर्मसिद्धान्तमनुसृत्य व्यवहर्तव्यम् इति विचारः महोदयेन सुष्ठु स्थापितः। भारतः विश्वगुरुः स्यात् इति महान् विचारः प्रस्थापितः महोदयेन। महोदय, भवतः संस्कृतदिनस्य कार्यक्रमेऽस्मिन् प्रकटीकृतैः वचोभिः वयं सर्वे प्रोत्साहिताः। कार्यक्रमेऽस्मिन् मानव्यशाखा अधिष्ठातुः पदम् अलङ्कुर्वाणः प्राध्यापक राजेश खरात महाभागस्य विशेष उपस्थितिः अत्र प्रेरणादात्री। महोदयेन संस्कृतभाषायाः व्याप्तिः देशविदेशेषु कथं वर्तते एतत् लीलया प्रस्थापितम्। संस्कृतभाषायाः प्रसारार्थं महोदयेन अस्माकं यत् उद्बोधनं कृतं तदर्थं महोदयाय हार्दान् धन्यवादान् निवेदयामः। ज्येष्ठाः प्राध्यापकाः, शोधछात्राः तथा च अन्ये सर्वे संस्कृतानुरागिणः अत्र समुपस्थिताः। अत्र अभ्यागताः मान्याः अलका बाकरे महोदया, श्रीनिवास वरखेड़ी महोदयः, वैशाली दापके महोदया, श्रीहरि गोकर्णकर महोदयः, मंदार भानुषे महोदयः तथा च ज्येष्ठाः प्राध्यापकाः संस्कृतानुरागिणः अत्र समुपस्थिताः, तदर्थं विद्वद्वर्येभ्यः हार्दाः धन्यवादाः। भवतः सर्वेषाम् उपस्थितिः अस्माकं कृते परममोदस्य कारणम्। भवतः सर्वे मुम्बई विद्यापीठ संस्कृत विभाग परिवारस्य सदस्याः एव। भवतः सहायम् अस्माकं कृते नूतन उत्साहं प्रददाति। संस्कृतदिनसमारोहस्य आयोजने रताः विभागस्य प्राध्यापकाः तथा च कार्यालयिनः जनाश्च
अत्र विशेषरूपेण उल्लेखनीयाः तेषां अविरतप्रयत्नैः विना न कार्यक्रमस्य साफल्यं श्रीवर्माङ्गायै महोदयायै रोहितमहोदयायै च तान्त्रिकसहाय्यार्थं भूरि भूरि धन्यवादाः कुलगुरुमहोदयस्य स्वीयसहायका भारतीचित्रे महोदया अत्र धन्यवादान् अर्हति अत्र श्रोतृरूपेण कार्यक्रमेऽस्मिन् उपस्थितेभ्यः सर्वेभ्यः पुनरेकवारं धन्यवादान् प्रयच्छामि सर्वे संस्कृतरक्षणार्थं प्रतिबद्धाः भवेयुः इति निश्चयं कुर्मः अयं संस्कृतस्नेहानुबन्धः सर्वेषां हृदयेषु चिरन्तनः स्यात् इति मङ्गलं कामयित्वा विरमामि वाग्विस्तरात् श्वः प्रभृति संशोधनस्य अन्तरङ्गम् इति व्याख्यानमालायाः प्रारम्भः भविष्यति चतुर्वादनतः पञ्चवादनपर्यन्तं व्याख्यानमालायाः प्रचलनं प्रतिदिनं संस्कृतसप्ताहकार्यक्रमे भविष्यति सर्वेभ्यः व्याख्यानमालायाः हार्दं निमन्त्रणं धन्यवादाः नमो नमः धन्यवादः बरखेडी महोदय राजेश खरात सर आणि शिरीष भिडेसगावकर सर आपले खूप खूप धन्यवाद भूरी भूरी धन्यवाद अर्पयामि आजचा कार्यक्रम आपल्या येण्यामुळे सफल झालेला आहे हे या ठिकाणी आम्हाला सांगायचं आहे विद्यार्थ्यांचा उदंड प्रतिसाद युट्यूबला मिळतो आहे आणि इथे सुद्धा आपली उपस्थिती आज वेगवेगळ्या ठिकाणी अनेकविध कार्यक्रम सुरू असल्यामुळे थोडीशी कमी झालेली आहे अशी दिसते आहे परंतु पुढच्या वेळेपासूनचे जे काही आपली संशोधनाची अंतरंग आहेत त्यामध्ये मात्र त्याला अजून उदंड प्रतिसाद मिळेल ह्याचा आशा मला आहे याची तर अशा प्रकारे आजचा कार्यक्रम आज आपला संपलेला आहे तेव्हा पुन्हा एकदा श्रीनिवास वरखेडी सर राजेश करात सर शिरीष भेटगावकर सर कुलगुरु महोदय सुहास पेडणेकर सर आशालता देशमुखबाई ज्या माजी कुलगुरू होत्या त्यांनी सुद्धा या कार्यक्रमासाठी शुभेच्छा आपल्याला दिलेल्या होत्या त्यांच्या प्रती सुद्धा पुन्हा एकदा मी धन्यवाद देऊन आपला कार्यक्रम आज इथे संपलेला आहे असे घोषित करते धन्यवाद वरखेडी महोदय भवान अत्र आगतवंत अस्माकं उत्साहं वर्धितवंत अतः भूरि भूरि धन्यवादान अर्पयामि धन्यवाद नमस्कार पुनश्च मिलामः पुनर्मिलामः पुनर्मिलामः धन्यवाद रोहित बंद कर मीटिंग आपली संपली आहे